अखिलाधारं श्रीरामम् आगमविनुतं श्रीरामम् अखिलाधारं श्रीरामम् आगमविनुतं श्रीरामम् इष्टरक्षणं श्रीरामम् ईप्सितफलदं श्रीरामम् श्रीरामम् राम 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 उग्रपूजितं श्रीरामम् ऊर्जितफलदं श्रीरामम् उग्रपूजितं श्रीरामम् ऊर्जितफलदं श्रीरामम् ऋषिगणवन्द्यं श्रीरामम् रुवारपक्षं श्रीरामम् ऋषिगणवन्द्यं श्रीरामम् रुवारपक्षं श्रीरामम् श्रीरामम् राम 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 रुचय स्तोत्रं श्रीरामम् लूननताघं श्रीरामम् रुचय स्तोत्रं श्रीरामम् लूननताघं श्रीरामम् एकविक्रमं श्रीरामम् ऐहिकफलदं श्रीरामम् श्रीरामम् राम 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 मोन्नुतिफलदं श्रीरामम् औदार्यवरं श्रीरामम् ओन्नुतिफलदं श्रीरामम् औदार्यवरं श्रीरामम् अद्भुतरूपं श्रीरामम् आमुष्मिकदं श्रीरामम् अद्भुतरूपं श्रीरामम् आमुष्मिकदं श्रीरामम् श्रीरामम् राम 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 कम्बुग्रीवं श्रीरामम् खरसंहारं श्रीरामम् कम्बुग्रीवं श्रीरामम् खरसंहारं श्रीरामम् गजराड्वरदं श्रीरामम् धनसदृशाङ्गं श्रीरामम् श्रीरामम् राम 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 राम
జజ్జుతికరణం శ్రీరామం చటులాస్త్రధరం శ్రీరామం జజ్జుతికరణం శ్రీరామం చటులాస్త్రధరం శ్రీరామం ఛందో వినుతం శ్రీరామం జలజాతాక్షం శ్రీరామం ఛందో వినుతం శ్రీరామం జలజాతాక్షం శ్రీరామం శ్రీరామం రామ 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 झषवररूपं श्रीरामं ज्ञेशात्मस्थं श्रीरामं झषवररूपं श्रीरामं ज्ञेशात्मस्थं श्रीरामं टिट्टिभहस्तं श्रीरामं थपूजाङ्घ्रिं श्रीरामं श्रीरामं राम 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 दापतिनाशं श्रीरामं धम्मन्त्रहरं श्रीरामं दापतिनाशं श्रीरामं धम्मन्त्रहरं श्रीरामं न क्रोधात्मं श्रीरामं तपनान्वयजं श्रीरामं न क्रोधात्मं श्रीरामं तपनान्वयजं श्रीरामं श्रीरामं राम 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 परिपालं श्रीरामं दशरथबालं श्रीरामं परिपालं श्रीरामं दशरथबालं श्रीरामं धरणीलोलं श्रीरामं नरहरिरूपं श्रीरामं श्रीरामं राम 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 परमपावनं श्रीरामं फल्गुणसुहृदं श्रीरामं परमपावनं श्रीरामं फल्गुणसुहृदं श्रीरामं बलिमददलनं श्रीरामं भण्डनसुदृशं श्रीरामं बलिमददलनं श्रीरामं भण्डनसुदृशं श्रीरामं श्रीरामं राम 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 राम
मन्मथजनकं श्रीरामं यमिजनवेद्यं श्रीरामं मन्मथजनकं श्रीरामं यमिजनवेद्यं श्रीरामं रघुकुलतिलकं श्रीरामं लक्ष्मीलोलं श्रीरामं श्रीरामं राम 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 वदनजितेन्दुं श्रीरामं शङ्करविनुतं श्रीरामं वदनजितेन्दुं श्रीरामं शङ्करविनुतं श्रीरामं षट्पदकान्तं श्रीरामं नरसिंहनाभं श्रीरामं षट्पदकान्तं श्रीरामं नरसिंहनाभं श्रीरामं श्रीरामं राम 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 हतदेवारिं श्रीरामं लक्ष्मणाग्रजं श्रीरामं हतदेवारिं श्रीरामं लक्ष्मणाग्रजं श्रीरामं वनजातदृशं श्रीरामं शफरसुनयनं श्रीरामं श्रीरामं राम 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 षड्वर्णज्ञं श्रीरामं सरसिजनयनं श्रीरामं षड्वर्णज्ञं श्रीरामं सरसिजनयनं श्रीरामं हतदेवारिं श्रीरामं क्षरणविरहितं श्रीरामं हतदेवारिं श्रीरामं क्षरणविरहितं श्रीरामं